तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि दाता स्वयं यं शंसन्ति हिरण्यगर्भमखिलत्रैलोक्य जीवात्मकम् यो भूस्पीतरजो विकार विकसन् नानासि सृक्षारसः सोऽयं विश्वविसर्गदत्तहृदय सम्पश्यमाणस्वयं बोधं कल्वणवाप्य विश्वविषयं चिन्ता कुलस्तस्ति वा तावत् त्वम् जगताम् पते तप हि वैकायसे वाणी मे नमशिश्रवश्रुतिसुखाम् कुर्वं तपः कोऽसौ मामवदत् जला पूर्णे जगन्मण्डले दिक्षुद्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता दिव्यं वर्ष सहस्रमात तपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयम् वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विकुरुते बाते जगद्भ्यो बहिः शोकक्रोध विमोख समुका भावास्तु दूरं गताः सान्द्रानन्दजरी च यत्र प्रकाशात्मके तत्ते दाम विभावितं विजयते वैकुण्ठरूपम् विभो यस्मिन्नाम चतुर्भुजा हरिमणिष्यामा तद्विशो नानाभूषणरत्नदीपितदिशो रत्नदीपितदिशो राजद्विमानालयाः भक्तिप्राप्त तथा विदोन्नतपदाः दीव्यन्ति दिव्या जनाः तत्ते दामनिरस्त सर्वशमलं वैकुण्ठ रूपम् नाना नानादिव्यवधू जनैरविवृता विद्युल्लता तुल्यया विश्वोन्मादनहृद्य विद्योतिता शान्तरा त्वत्पादाम्बुजसौरभैक स्वयं लक्ष्यते यस्मिन् विस्मयनीय दिव्यविभवं तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपदे रत्नासनाद्यासितम् भास्वत्कोटिलसत्किरीटकटकाद्या कल्पदीप्ता श्रीवत्साङ्कितमातकौस्तुभमणिच्छायारुणं कारणं विश्वेषां तव रूपमैक्षतविदिस्तत्ते वि बो बातु मे कालाम्बोधकलाय कोमलरुचि क्रेण चक्रं दिशाम् आवृन्वाणमुदार मन्दहसि तस्यन्दप्रसन्नाननम् राजत्कम्बुगदारि पङ्कजधर स्रष्टुस्तुष्टिकरं वपुस्तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा हर्षावेशवशम् वदो निपतितः प्रीत्या भवन् जानास्येव मनीषितं मम विभो ज्ञानम् तदापादय द्वैता द्वैत भव स्वरूप परमित्या आताम्रे चरणे विनम्रमततं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिर्बन्धोऽपि सञ्जायते इत्याभाष्यगिरं प्रतोष्य नितरां तच्चित्तगूढस्वयम् सृष्टौ तम् समुदैरयस भगवन् उल्लासयोल्लागताम् श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द